नमः सर्वेभ्यः। अस्माकं न्यायवर्गे भवतां सर्वेषां स्वागतम्। अत्र तत्र द्रव्याणि पृथ्व्यप्तेजोकालदेगात्ममनांसि न एव इत्यत्र विभजनं द्रव्याणां विभजनं जातम्। अनन्तरं तत्र अन्धकारः किमर्थं दशमद्रव्यं नास्ति इति तदपि निराकृतं, पूर्वपक्षिणा मतं निराकृतम्। इदानीं ततः अग्रे वयं गच्छामः। द्रव्यत्वं जातिमत्वं गुणवत्वं वा द्रव्यसामान्यलक्षणं। लक्ष्यैकदेश अवृत्तित्वम् अव्याप्तिः यथा गोः कपिलत्वम्। अलक्ष्ये लक्षणस्य वर्तनम् अतिव्याप्तिः यथा गोः शृङ्गित्वम्। लक्ष्यमात्र अवृत्तित्वम् असम्भवः यथा गोः एकशपवत्वम्। एतद् दूषणत्रयरहितः धर्मः लक्षणं स एव असाधारणधर्मः इत्युच्यते। लक्ष्यतावच्छेदकसमनीयतत्वम् असाधारणत्वम्। व्यावर्तकस्यैव लक्षणत्वे व्यावृत्तौ अविधेयत्वादौ च अतिव्याप्तिः तद्वारणाय तद्भिन्नत्वं धर्मविशेषणं ध्येयम्। व्यवहारस्यापि लक्षणप्रयोजनत्वे तन्न ध्येयम्। व्यावृत्तेः अपि व्यवहारसाधनत्वात्। सो अत्र द्रव्यस्य लक्षणं सामान्यलक्षणं किम् इत्यत्र उक्तमस्ति। द्रव्यत्वजातिमत्वं गुणवत्वम् इत्युक्तं। तत्र द्रव्यत्वजातिमत्वं गुणवत्वम् इत्युक्ते तत्र द्रव्यत्वम् इति जातिः यत्र वर्तते अथवा यत्र गुणः समवायसम्बन्धेन यत्र वर्तते तदेव द्रव्यम् इति वयं वदामः। जातिमान् अथवा गुणवान् यः अस्ति तदेव द्रव्यम् इति वयं वदामः, तदेव सामान्यलक्षणम् अस्ति। तर्हि इदानीं लक्षणं नाम किम् इति चेत् तत्र त्रयः दोषाः अपि न भवेयुः, यथा अतिव्याप्ति अव्याप्ति असम्भवदोषाः न भवेयुः। तर्हि लक्ष्यैकदेश अवृत्तित्वम् अव्याप्तिः। लक्ष्ये कुत्रचित् वर्तते कुत्रचित् न वर्तते चेत् अव्याप्तिः। यथा गोः कपिलत्वं। गवी कपिलत्वं सर्वत्र वर्तते इति नास्ति। श्वेतगवी वर्तते, कृष्णागवी वर्तते इत्येवं रीत्या गोषु तत्र भिन्नभिन्नवर्णाः सन्ति। तर्हि गोः कपिलत्वं गोः लक्षणम् इति वयं वदामः चेत् अव्याप्ति दोषेण ग्रस्तं लक्षणं, यतोहि कपिलत्वं सर्वत्र न वर्तते। अलक्ष्यवृत्तित्वम् अतिव्याप्तिः। यत्र अतिव्याप्तिः इति वयं वदामः तत्र यादृशलक्षणं यत् लक्ष्ये वर्तते परन्तु अलक्ष्ये अपि वर्तते। यथा गोः शृङ्गित्वम् इति यः धर्मः गोषु वर्तते परन्तु महिष्यादिषु अपि शृङ्गित्वं वर्तते इति कृत्वा अलक्ष्ये अपि लक्षणं गच्छति इति कृत्वा अतिव्याप्तिदोषेण ग्रस्तं लक्षणं। लक्ष्यमात्र अवर्तनम् असम्भवः इत्युक्ते यः धर्मः लक्षणम् इति वयं वदामः सः धर्मः लक्ष्ये कुत्रापि नास्ति। यथा गोः शपवत्वं। तर्हि गवी तु शपवत्वं नास्ति, गवी तु द्विशपवत्वमेव वर्तते। अश्वादिषु शपवत्वं वर्तते। अतः गोषु कुत्रापि एकशपवत्वं नास्ति इति कृत्वा अव्याप्तिदोषः वर्तते यदि गोः लक्षणम् एकशपवत्वम् इति वदामः। तर्हि एतादृश दूषणत्रयरहितः यः धर्मः सः धर्मः एव लक्षणम् इति वयं वदामः। यथा गौः सास्नादिमत्वम् इति लक्षणं। गौः सास्नादिमत्वम् इति लक्षणं। सास्नादिः इत्युक्ते तत्र ककुदादयः इत्युक्ते तत्र गवी गलस्य अधोभागे चर्मविशेषः यद् वर्तते तद् सास्नम् इति वयं वदामः, सास्ना इति वदामः। तर्हि तादृशविशेषः धर्मः गोः लक्षणं। सः एव असाधारणधर्मः इति उच्यते। एतादृशधर्मः असाधारणधर्मः इति उच्यते। असाधारणत्वं नाम किम् इति चेत् तत्र उक्तं लक्ष्यता अवच्छेदकसमनीयतत्वम् असाधारणधर्मः। तर्हि लक्ष्यता समनीयतत्वं नाम लक्ष्यता अवच्छेदकव्याप्यत्वे सति लक्ष्यता अवच्छेदकव्यापकत्वं। समनीयतत्वं नाम
यः धर्मः लक्षणत्वेन अस्माभिः स्वीकृतः सः धर्मः तत्र लक्ष्यता अवच्छेदकस्य व्याप्यम् अपि भवेत् व्यापकमपि भवेत् इति इदानीं तत्र उदाहरणार्थं शासनादिमत्वं गोः लक्षणम् इति वदामः चेत् शासनादिमत्वे लक्ष्यता अवच्छेदकव्याप्यत्वम् अपि भवेत् लक्ष्यता अवच्छेदकव्यापकत्वम् अपि भवेत् शासनादिमत्वम् इति लक्षणं तस्मिन् तद् लक्षणं व्यापकमपि भवेत् व्याप्यमपि भवेत् लक्ष्यतावच्छेदकस्य तदा एव शासनादिमत्वं गोः लक्षणम् इति वक्तुं शक्नुमः इदानीम् अत्र लक्ष्या अत्र गौः वर्तते गवी लक्ष्यता वर्तते तर्हि लक्ष्यता अवच्छेदकं भवति गोत्वं लक्ष्यता अवच्छेदकव्याप्यत्वं नाम अत्र लक्ष्यता अवच्छेदकव्याप्यत्वम् इत्युक्ते तत्र लक्ष्यतावच्छेदकं गोत्वं तत्र व्याप्यत्वं नाम तदभाववत् अवृत्तित्वं व्याप्यत्वं नाम तदभाववत् अवृत्तित्वं तत् नाम लक्ष्यतावच्छेदकं तदभावः लक्ष्यता अवच्छेदकाभावः इत्युक्ते गोत्वाभावः तर्हि गोत्वाभावः लक्ष्यता अवच्छेदकाभाववान् भवति महिषः महिषादयः तर्हि महिषे गोत्वं नास्ति तर्हि लक्ष्यता अवच्छेदक अभाववत् वृत्ति भवति महिषत्वं महिषत्वं तु महिषे एव वर्तते लक्ष्यता अवच्छेदक अभाववत् अवृत्तित्वं महिषत्वे लक्ष्यता अवच्छेदक अभाववत् अवृत्ति भवति लक्ष्यता अवच्छेदक अभाववत् वृत्तित्वं महिषत्वे लक्ष्यता अवच्छेदक अभाववत् अवृत्ति भवति शासनादिमत्वं तर्हि लक्ष्यता अवच्छेदक अभाववत् अवृत्तित्वं शासनादिमत्वे वर्तते इति कृत्वा शासनादिमत्वं व्याप्यं भवति लक्ष्यतावच्छेदकस्य एवं तत्र लक्षणं शासनादिमत्वं लक्ष्यतावच्छेदकस्य व्यापकमपि अस्ति वा इति वयं पश्यामः चेत् पुनः एवमेव लक्ष्या अस्ति गौः तत्र लक्ष्यता वर्तते लक्ष्यतायाः अवच्छेदकं गोत्वं तर्हि लक्ष्यतावच्छेदकव्यापकत्वं नाम तदधिकरणवृत्ति अत्यन्ताभाव अप्रतियोगित्वं तर्हि तत् इत्युक्ते लक्ष्यता अवच्छेदकं तस्मिन् अधिकरणे यः अत्यन्ताभावः इत्युक्ते तत्र लक्ष्यतावच्छेदकम् अस्ति शासनादिमत्वं तस्य अधिकरणमस्ति गौः गवी तादृश अत्यन्ताभावः अत्र महिषत्वम् इत्यादि अत्यन्ताभावः अस्ति तर्हि तस्य अप्रतियोगित्वं शासनादिमत्वे आयाति प्रतियोगित्वमेव महिषादिषु वर्तते यतोहि तत्र अत्यन्ताभावस्य प्रतियोगी भवति महिषादयः महिषादिषु प्रतियोगित्वं वर्तते प्रतियोगित्वं तु शासनादिमत्वम् एव भवति इति कृत्वा लक्ष्यतावच्छेदकव्यापकत्वमपि शासनादिमत्वे आगतम् इति कृत्वा तत्र लक्षणसमन्वयः जायते लक्ष्यतावच्छेदकव्याप्यत्वे सति लक्ष्यतावच्छेदकव्यापकत्वम् इति समनीयतत्वम् इति तु शासनादिमत्वे आगतम् अतः शासनादिमत्वम् इति तत्र लक्षणस्य लक्षणसमन्वयः तस्मिन् जातम् इति कृत्वा शासनादिमत्वं गोः लक्षणम् इति वयं वक्तुं शक्नुमः तर्हि इदानीं ततः अग्रे व्यावर्तकस्य एव लक्षणत्वे व्यावृत्तौ अभिधेयत्वादौ च अतिव्याप्तिवारणाय तद्भिन्नत्वं धर्मविशेषणं ध्येयम् इत्युक्ते तत्र लक्षणस्य प्रयोजनं किम् इति चेत् तत्र दलद्वयं भवति लक्षणस्य प्रयोजनं व्यावृत्तिः अथवा व्यवहारः किमर्थं लक्षणं क्रियते इति चेत् अयं पदार्थः अस्मात् भिन्नः इति व्यवहारः भवति इत्युक्ते तत्र भेदः वर्तते द्वयोः मध्ये भेदः वर्तते इत्युक्ते पदार्थानाम् अभिज्ञानार्थमेव लक्षणं क्रियते तर्हि तत्र व्यावृत्तिः एव तत्र लक्षणस्य प्रयोजनम् इति वयं वदामः चेत् यत्र अभिधेयत्वम् इत्युक्ते पदार्थानां नामकरणं प्रमेयत्वं पदार्थानां ज्ञानम् इत्यादिकं सर्वत्र वर्तते तर्हि एवं वर्तते चेत् तत्र व्यावृत्तकस्य एव लक्षणत्वे व्यावृत्तौ अभिधेयत्वौ इत्यादौ अतिव्याप्तिः भवति अतिव्याप्तिवारणाय किञ्चित् तत्र लक्षणं केवलं लक्ष्यता अवच्छेदकसमनीयतत्वम् इति एव वदामः चेत् पर्याप्तं नास्ति
तत्र इतोपि किञ्चित् तत्र वक्तव्यं यत् तत्र लक्ष्यतावच्छेदकसमनीयतत्त्वं व्यावर्तकभिन्नत्वे सति अभिधेयत्वभिन्नत्वे सति इति एवं रीत्या किमपि तत्र इतोपि परिष्कारः करणीयः, तदानीमेव अन्यत्र अतिव्याप्तिः न भवति इति तत्र दत्तमस्ति। अनन्तरं तत्र उक्तमस्ति यदि व्यवहारः एव लक्षणस्य प्रयोजनम् इति वयं वदामः, व्यवहारार्थं तु यद् लक्षणम् उक्तमस्ति पूर्वं लक्ष्यतावच्छेदकसमनीयतत्त्वं तद् लक्षणं पर्याप्तमस्ति, तत्र इतोपि योजनीयम् इति नास्ति। तत्र व्यावर्तकभिन्नत्वे सति अभिधेयत्वादौ अभिधेयत्वाद भिन्नत्वे सति इत्येवं रीत्या किमपि अधिकं वक्तव्यम् इति नास्ति। तत्र व्यवहारः एव प्रयोजनं, लक्षणस्य प्रयोजनं, तत्र एतत् सर्वं मास्तु इति व्यावृत्तेः अपि व्यवहारसाधनत्वात् इत्युक्ते तत्र यदा व्यवहारार्थं वयं वदामः अयं पदार्थः अस्मात् भिन्नः इति व्यवहारं वयं कुर्मः, तर्हि व्यवहारेण एव वयं ज्ञातुं शक्नुमः इदम् अस्मात् भिन्नम् इति वयं ज्ञातुं शक्नुमः। अतः तत्र व्यावृत्तिः अपि तत्रैव सिद्ध्यति, अतः लक्षणस्य परिष्कारः न आवश्यकः इति अत्र दत्तमस्ति। एवं ननु गुणवत्वं न द्रव्यसामान्यलक्षणम् आद्यक्षण अवच्छिन्नघटे उत्पन्नविनष्टे घटे च अव्याप्तिः इति चेत् न जातिमत्वस्य विवक्षितत्वात्। ननु एवम् अपि एकं रूपं रसात् पृथक् इति व्यवहारात् रूपादौ अतिव्याप्तिः इति चेत् एकार्थसमवायात् एव तादृशव्यवहार उपपत्तौ गुणे गुणान् अङ्गीकारात्। तर्हि इदानीं तत्र पूर्वपक्षी पृच्छति, भवान् उक्तवान् द्रव्यत्वजातिमत्वं। Screen share is gone. I don't know. Screen sharing is gone. Okay, I'll see. Sorry to interrupt you. No worries. ननु गुणवत्वं न द्रव्यसामान्यलक्षणम् आद्यक्षण अवच्छिन्नघटे उत्पन्नविनष्टे घटे च अव्याप्तिः इति चेत् न गुणसमानाधिकरणसत्ताभिन्नजातिमत्वस्य विवक्षितत्वात्। ननु एवमपि एकं रूपं रसात् पृथक् इति व्यवहारात् रूपादौ अतिव्याप्तिः इति चेत् न एकार्थसमवायाद् एव तादृशव्यवहार उपपत्तौ गुणे गुणानङ्गीकारात् इति तत्र दत्तमस्ति। इत्युक्ते तत्र इदानीं पूर्वपक्षी पृच्छति, भवान् उक्तवान् गुणवत्वं द्रव्यत्वजातिमत्वम् इति द्रव्यसामान्यलक्षणं, तर्हि गुणवत्वं कथं तत्र गुणवत्वं द्रव्यसामान्यलक्षणं भवितुमर्हति? यतोहि यदि गुणत्वं द्रव्यसामान्यलक्षणं तर्हि सर्वेषु द्रव्येषु भवेत्, गुणः सर्वेषु द्रव्येषु भवेत्, परन्तु यत् द्रव्यम् इदानीमेव उत्पन्नं आद्यक्षणे घटे नैयायिकानां मतमस्ति आद्यक्षणे घटे गुणाः न भवन्ति इति नैयायिकानां मतं। यतोहि तत्र कार्यकारणभावस्य निर्वाहार्थं द्वितीयक्षणे एव गुणाः उत्पद्यन्ते इति नैयायिकानां मतं। तर्हि प्रथमक्षणे द्रव्ये गुणः नास्ति खलु, प्रथमक्षणे द्रव्यं गुणवान् नास्ति, तर्हि कथम् एतादृशलक्षणं लक्षणे दोषः अस्ति खलु, सर्वत्र तत्र अव्याप्तिः अस्ति खलु इति प्रश्नः। तदानीम् अपि च तत्र उत्पन्नविनष्टे घटे इत्युक्ते इदानीमेव घटः उत्पन्नः, अनन्तरम् इदानीमेव घटः नष्टः, इदानीम् उत्पन्नघटः तस्मिन्नेव क्षणे नष्टः अपि जायते, तादृशघटे तत्र गुणः नास्ति, न भवति खलु इति अव्याप्तिः अस्ति खलु इति सः वदति। तर्हि अत्र गुणवत्वं नाम किम् इति चेत् गुणसमानाधिकरणसत्ताभिन्नजातिमत्वस्य विवक्षितत्वात्। तर्हि अत्र किं विवक्षितं, गुणवत्वम् इत्यनेन किं विवक्षितम् इति चेत् गुणसमानाधिकरण, गुणः यत्र भवति यस्मिन् अधिकरणे भवते तत्र यत् जाति वर्तते, सत्ताभिन्नजाति यत् वर्तते तादृशजातिमान् एव अत्र विवक्षितं, तदेव द्रव्यं, तदेव द्रव्यत्वम्। अत्र गुणः यत्र भवते तस्मिन् अधिकरणे जातिः भवति, सत्ताभिन्नजातिः
यथा तत्र द्रव्यत्वम् इति जातिः वर्तते तादृशमेव अत्र विवक्षितमस्ति, न तु साक्षात् गुणः इति स्पष्टीक्रियते। तदनन्तरं तत्र पुनः अत्र पृच्छति ननु एवमपि एकम्, अपि च एतादृशव्यवहारः अपि लोके अस्ति खलु, यत् रूपं रसात् पृथक् इति। अत्र उक्तं लक्षणस्य प्रयोजनं व्यावृत्तिः वा व्यवहारः वा, तर्हि व्यावृत्तिः केवलं द्रव्यस्थले एव अस्ति इति न। इदानीम् अहं वदामि तत्र रूपं रसात् भिन्नं, रूपं रसात् पृथक् इति अहं वदामि चेत् तदानीं तत्र रूपं द्रव्यमिव तत्र रसात् भिन्नम् इति वदति, तर्हि तत्रापि अतिव्याप्तिः भवति वा, रूपं रसात् पृथक् इति वयं वदामः, तादृशव्यवहारात् रूपादौ अतिव्याप्तिः भवति वा इति चेत् तथा नास्ति। जनाः एवं रीत्या वदन्ति रूपं रसात् पृथक् इति किमर्थं वदति इति चेत्, यतोहि रूपम् अपि च रसं द्वयमपि एकत्र एकस्मिन् द्रव्ये एव भवति। घटे एव रूपमपि अस्ति, रसः अपि वर्तते, तदर्थम् एतादृशव्यवहारं कुर्वन्ति। परन्तु वस्तुतः गुणे गुणान् अङ्गीकारः, तत्र रूपे रसः न भवितुम् अर्हति, यतोहि गुणे गुणस्य अङ्गीकारः नास्ति इति अत्र दत्तमस्ति। इति कृत्वा ततः अग्रे तत्र गुणानां विभागः आरप्स्यते अग्रे। अत्र कोऽपि प्रश्नः अस्ति वा, नो चेत् अत्र स्थगनं कुर्मः। एकः प्रश्नः तत्र गुणसामानाधिकरणसत्ताभिन्नजातिमत्वस्य विवक्षितत्वात् इति अन्तिमवाक्यात् पूर्वम् अस्ति किल, वान्तिकं वाक्यं। तत्र सत्ताभिन्नजातिमत्वस्य इति सत्ता एव जातिः अस्ति किल? सत्ता जाति न, सत्ता इत्युक्ते परम् अपरम् इति। जातिः इत्युक्ते यथा तत्र द्रव्येषु द्रव्यत्वम् इति जातिः, सत्ता इति भिन्नजातिः। सत्ता जातिः सर्वेषु द्रव्येषु वर्तते, एक्सिस्टेन्स् इति जातिः सर्वासु द्रव्येषु वर्तते, परन्तु तादृशजातिः नास्ति, तद् भिन्नजातिः अत्र विवक्षितः। अत्र जातिमत्वम् इत्युक्ते यथा द्रव्यत्वं, यथा घटे घटत्वं, पटे पटत्वम् इति तादृशजातिः विवक्षितः, न तु सत्ता। सत्ता तु सर्वेषु द्रव्येषु वर्तते। सत्ता तु सर्वेषु द्रव्येषु वर्तते, परन्तु अस्तु, सत्ता भिन्नत्वं किम् अस्ति, किमपि नास्ति किल, सत्ता तु सर्वेषु अस्ति, तर्हि जाति सत्ता भिन्नजातिमत्वम् इत्युक्ते यथा घटत्वं पटत्वम् इति, घटत्वं भिन्नं सत्ता भिन्नं खलु, सत्ता इति सर्वत्र। अस्तु एवं वा, अस्तु सत्ता भिन्नजातिवत्वम् इत्युक्ते सत्ता इत्युक्ते सर्वत्र वर्तते, तेन भेदं ज्ञातुं न शक्नुमः। इत्युक्ते द्रव्यस्य लक्षणं गुणसमानाधिकरणसत्ता इति वयं वदामः चेत् तर्हि सत्तात्वं न केवलं द्रव्येषु वर्तते, अन्येषु अपि वर्तते, गुणेषु अपि वर्तते, कर्मसु अपि वर्तते, सर्वत्र वर्तते, परन्तु अत्र सत्ता न विवक्षिता, सत्ता भिन्ना जातिः विवक्ष्यते। सत्ता भिन्ना जातिः इत्युक्ते घटत्वं पटत्वम् इत्यादिकम्। अस्तु भगिनि, स्थगनं कुर्मः, तस्मात् एकवारं शृणोमि, एकवारं श्रोतव्यमस्ति। अस्तु तर्हि धन्यवादः, नमस्कारः।